वाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिता नमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाघोरप्रियपृथ्वीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा महर्षे लोकाधिष्ठानवद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्ति नः स्वस्ति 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 दक्षिणः अरौधः कुण्डली चक्रे विक्रम्युर्निदशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यः